श्रीदिव्यथर्वशीर्षम् ॐ सर्वे वै देवा देवीमुपतस्तुः काशी त्वं महादेवीति सा ब्रवीत अहं ब्रह्मस्वरूपिणी मतः प्रकृति पुरुषात्मकं जगत् शून्यं च शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्माणि वेदितव्ये अहं पञ्चभूतान्य पञ्चभूतानि अहम् अखिलं जगत् वेदोऽहम् वेदोऽहम् विद्याहम् अविद्याहम् अजाहम् अनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहम् रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वे देवेः अहम् मित्रा वरुणो बुभो बिभर्मि अहम् इन्द्राग्नि अहम् अश्विना बुभौ अहम् सोमं तुष्टारं पूकणं भगं दधामि अहम् विष्णुमुरुक्रमं ब्राह्मणमुत प्रजापतिं दधामि अहम् ददामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहम् राष्ट्रीसंगमनि वसूनां चीकीतुषी प्रथमा जग्गियानाम् अहम् सुवे पितरमस्य मूदन् मम योनिरप्सन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणताश्मतां ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणं प्रपद्यामहे सुरानाशैत्रे ते नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति शानो मन्द्रेशमूर्जं दुहाना धेनुर्वागस्मानुपसुष्टुते तु कालरात्रिं ब्रह्मस्तुतां वैष्णवीस्कन्दमातरं सरस्वतीमदितिं दक्षदुहितरं नमामः पावनां शिवां महालक्ष्मै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्यजनिष्ठ दक्षया दुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिर्गुहा हषा मातरिश्वा ब्रह्मिन्द्रः पुनर्गुहा शकला मायया च पुरुच्छैषा विश्वमाता दिविद्योम एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः शैषाष्टौ वसवः शैषेकादश रुद्राः शैषाद्वादशादित्याः शैषा विश्वे देवाः सोमपा असोमपाश्च शैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः शैषा सत्वरजस्तमांसि शैषा ब्रह्मा विष्णुरुद्ररूपिणी शैषा प्रजापतिन्द्रमनवः शैषा ग्रहनक्षत्रज्योतिषी कला काष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं भुक्ति मुक्ति प्रदायिनी अनंतां विजयां शुद्धां शरण्यां शिवदां शिवां वियदीकार संयुक्तं वीतिहोत्र समन्वितं अर्दंदुलसितं दिव्याबीजं सर्वार्थसाधकं एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाङ्माया ब्रह्मसुस्तस्मात् षष्ठं वक्त्रसमन्वितं सूर्यो वामशुद्धबिन्दुः संयुक्तश्चात्रतीयकः
नारायणेन सम्मिश्रो वायुश्चाधर्युक्ततः विच्छिन्नवाणपूर्णस्यान् महदानन्ददायकः हृतपुण्डरीकमध्यस्थां प्रातःसूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवशनां भक्तकामद्दुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया यस्य अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्य लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्य जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अज्ञेयानन्ता लक्ष्या जैका नैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीं इदम् अथर्वशीर्षं यो धीते स पञ्चा अथर्वशीर्ष जपफलमाप्नोति इदम् अथर्वशीर्षं मज्ञात्वा योचां स्थापयति शतलक्षं प्रदत्वापि सोचा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृता दशवारं पठेद्यस्तु सद्य पापे प्रमुच्यते महादुर्गाणि करति महादेव्याः प्रसादतः सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातःप्रयुज्यानो अपापो भवति निशीथे तुरीयसन्ध्यायां जपत्वा वाक्शुद्धिर्भवति नूतनायां प्रतिमायां जपत्वा देवतासान्निध्यं भवति प्राणप्रतिष्ठायां जपत्वा प्राणानां प्रतिष्ठा भवति भौमास्मिन्यां महादेवी सन्निधौ जपत्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद इत्युपनिषद् ॐ श्रीदुर्गार्पणमस्तु बोलो श्री दधीमती मात की जय।